ॐ अथ श्री सूर्यस्तोत्रम्। विकर्तनो विवस्वाश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्महेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येषा स्तव इष्टः सदारवेः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सुरराजेति मित्रेति सुमना स्मरन् पुमान् प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणाशु प्रकल्पितं य इदं पठेत् भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुम् अशक्यं वर्षकोटिभिः। विकर्तनो विवस्वाश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्महेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येषा स्तव इष्टः सदारवेः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सुरराजेति मित्रेति सुमना स्मरन् पुमान् प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणाशु प्रकल्पितं य इदं पठेत् भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुम् अशक्यं वर्षकोटिभिः। विकर्तनो विवस्वाश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्महेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येषा स्तव इष्टः सदारवेः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सुरराजेति मित्रेति सुमना स्मरन् पुमान् प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणाशु प्रकल्पितं य इदं पठेत् भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुम् अशक्यं वर्षकोटिभिः। विकर्तनो विवस्वाश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्महेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येषा स्तव इष्टः सदारवेः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सुरराजेति मित्रेति सुमना स्मरन् पुमान् प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणाशु प्रकल्पितं य इदं पठेत् भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुम् अशक्यं वर्षकोटिभिः। विकर्तनो विवस्वाश्च मार्तण्डो भास्करो रविः
लोकप्रकाशकः श्रीमान् लोकचक्षुर्महेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येषा स्तव इष्टः सदारवेः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सुरराजेति मित्रेति सुमना स्मरन् पुमान् प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणासु प्रकल्पितं य इदं पठेत् भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुम् अशक्यं वर्षकोटिभिः विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्महेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येषा स्तव इष्टः सदारवेः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सुरराजेति मित्रेति सुमना स्मरन् पुमान् प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणासु प्रकल्पितं य इदं पठेत् भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुम् अशक्यं वर्षकोटिभिः विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्महेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येषा स्तव इष्टः सदारवेः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सुरराजेति मित्रेति सुमना स्मरन् पुमान् प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणासु प्रकल्पितं य इदं पठेत् भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुम् अशक्यं वर्षकोटिभिः विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्महेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येषा स्तव इष्टः सदारवेः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सुरराजेति मित्रेति सुमना स्मरन् पुमान् प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणासु प्रकल्पितं य इदं पठेत् भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुम् अशक्यं वर्षकोटिभिः विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्महेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः
तपनस्तापनश्चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येषा स्तव इष्टः सदारवेः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सुरराजेति मित्रेति सुमना स्मरन् पुमान् प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणाशु प्रकल्पितं य इदं पठेत् भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुम् अशक्यं वर्षकोटिभिः विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्महेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनस्तापनश्चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येषा स्तव इष्टः सदारवेः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सुरराजेति मित्रेति सुमना स्मरन् पुमान् प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणाशु प्रकल्पितं य इदं पठेत् भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुम् अशक्यं वर्षकोटिभिः विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्महेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनस्तापनश्चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येषा स्तव इष्टः सदारवेः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सुरराजेति मित्रेति सुमना स्मरन् पुमान् प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणाशु प्रकल्पितं य इदं पठेत् भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुम् अशक्यं वर्षकोटिभिः विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्महेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनस्तापनश्चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येषा स्तव इष्टः सदारवेः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सुरराजेति मित्रेति सुमना स्मरन् पुमान् प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणाशु प्रकल्पितं य इदं पठेत् भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुम् अशक्यं वर्षकोटिभिः विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्महेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनस्तापनश्चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येषा
स्तव इष्टः सदा रवेः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सुरराजेति मित्रेति सुमना स्मरन् पुमान् प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणासु प्रकल्पितं य इदं पठेत् भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुम् अशक्यं वर्षकोटिभिः विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्महेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येषा स्तव इष्टः सदा रवेः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सुरराजेति मित्रेति सुमना स्मरन् पुमान् प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणासु प्रकल्पितं य इदं पठेत् भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुम् अशक्यं वर्षकोटिभिः विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्महेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येषा स्तव इष्टः सदा रवेः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सुरराजेति मित्रेति सुमना स्मरन् पुमान् प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणासु प्रकल्पितं य इदं पठेत् भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुम् अशक्यं वर्षकोटिभिः विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्महेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येषा स्तव इष्टः सदा रवेः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सुरराजेति मित्रेति सुमना स्मरन् पुमान् प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणासु प्रकल्पितं य इदं पठेत् भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुम् अशक्यं वर्षकोटिभिः विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्महेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येषा स्तव इष्टः सदा रवेः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सुरराजेति मित्रेति सुमना स्मरन्
पुमान् न प्राप्नुयात् दुःखम् शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारम् सूर्येणासु प्रकल्पितम् य इदं पठेत् भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुम् अशक्यं वर्षकोटिभिः।